न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातः त्वदनुसरणं क्लेशहरणम् विधेरज्ञानेन द्रविणविरहेणालसतया विधेया शक्त्यत्वात् तव चरणयोर्याच्युतिरभूत् तदेतत् क्षन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलतरलोऽहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातः मातः तव चरण सेवान रचिता न वा दत्तं देवि द्रविणमपि भूयः तव मया तथापि त्वं स्नेहं मयि निरुपमं यत् प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविधसेवाकुलतया मया 85 अधिकमपनीते तु वयसि इदानीं चेन्मातः तव यदि कृपा नापि भविता निरालम्बोलम्बोदरजननिकं यामि शरणं श्वपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्को रङ्को विहरति चिरं कोटिकनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदं जनः को जानीते जननि जपनीयं जपविधौ चिताभस्मालेपो गरलमशनं देक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपतिः कपालीभूतेशो भजति जगदीशैकपदवीं भवानि त्वत्पाणि ग्रहणपरिपाटी फलमिदं न मोक्षस्याकाङ्क्षा भवविभववाञ्छापि च न मे न विज्ञानापेक्षा शशिमुखिसुखेच्छापि न पुनः अतस्त्वां संयाचे जननि जननं यातु मम वै मृडानि रुद्राणि
शिव शिव भवानीति जपतः नाराधितासि विधिना विविधोपचारैः किं किं रोक्षचिन्तनपरैर्न कृतं वचोभिः श्यामे त्वमेव यदि किञ्चन मय्यनाथे दत्से कृपामुचितमम्ब परं तवैव आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छठत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति जगदम्ब विचित्रम् अत्र किम् परिपूर्णा करुणास्ति चेन्मयि अपराध परम्परा परं न हि माता समुपेक्षते सुतं मत्समः पातकी नास्ति पापाग्नि तत्समान हि एवं ज्ञात्वा महादेव यथा योग्यं तथा कुरु एवं ज्ञात्वा महादेव यथा योग्यं तथा कुरु एवं ज्ञात्वा महादेव यथा योग्यं तथा कुरु। इति श्री शंकराचार्य विरचितं देव्यपराधक्षमापणस्तोत्रं सम्पूर्णं। श्री दुर्गार्पणमस्तु।